श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं एकषष्टितमः सर्गः। ततो रामो महातेजा धनुराधाय वीर्यवान् किरीटिनं महाकायं कुम्भकर्णं ददर्शः। तं दृष्ट्वा राक्षसश्रेष्ठं पर्वताकारदर्शनं क्रममाणमिवाकाशं पुरा नारायणं यथा सतोयाम्बुदसङ्काशं काञ्चनाङ्गदभूषणं दृष्ट्वा पुनः प्रदुद्राव वानराणां महाचमूः। विद्रुतां वाहिनीं दृष्ट्वा वर्धमानं च राक्षसं सविस्मितमिदं रामो विभीषणम् उवाचः। कोऽसौ पर्वतसङ्काशः किरीटीहरिलोचनः लङ्काम्यां दृश्यते वीरः सविद्रुविदिवव्योतो यदः पृथिव्यां केतुभूतोऽसौ महानेकोऽत्र दृश्यते यं दृष्ट्वा वानराः सर्वे विद्रवन्ति यतस्ततः। आचक्ष्वसु महान् कोऽसौ रक्षो वा यदि वासुरः मयैवं विदं भूतं दृष्टपूर्वं कदाचन सम्पृष्टो राजपुत्रेण रामेण क्लिष्टकर्मणा विभीषणो महाप्रज्ञः काकुत्स्थमिदमब्रवीत् येन वैवस्वतो युद्धे वासवश्च पराजितः सैष विश्रवसः पुत्रः कुम्भकर्णः प्रतापवान् अस्य प्रमाणसदृशो राक्षसोऽन्यो न विद्यते। एतेन देवायुधि दानवाश यक्षा भुजङ्गा पिशिताशनाश्च गन्धर्वविद्याधरपन्नगाश सहस्रशोराघव सम्प्रग भग्नाः शूलपाणिं विरूपाक्षं कुम्भकर्णं महाबलं हन्तुं न त्रिदशः कालो अयमिति मोहिताः। प्रकृत्या ह्येष तेजस्वी कुम्भकर्णो महाबलः अन्येषां राक्षसेन्द्राणां वरदानकृतं बलं बालेन जातमात्रेण क्षुधार्तेन महात्मना भक्षितानि सहस्राणि प्रजानां सुबहून्यपि तेषु संभक्ष्यमाणेषु प्रजा भयनिपीडिताः यान्ति स्म शरणं शक्रं तमप्यर्थं न्यवेदयन् स कुम्भकर्णं कुपितो महेन्द्रो जगानवज्रेण शितेन वज्री स शक्रवज्राभिहतो महात्मा चचालकोपाच्च भृशं ननाद तस्य नानद्यमानस्य कुम्भकर्णस्य रक्षसः श्रुत्वा निनादं विस्त्रस्ताः प्रजा भूयो वितस्त्रसुः। ततः क्रुद्धो महेन्द्रस्य कुम्भकर्णो महाबलः निष्कृष्यैरावतादृन्दन्तं जगानोरसि वासवं कुम्भकर्णप्रहारार्थो विजज्वालसवासवः। ततो वेषितु सहसा देवा ब्रह्मर्षि दानवाः प्रजापि सह शक्रश्च ययौ स्थानं स्वयंभुवः। कुम्भकर्णस्य दौराद्यं शशंसुस्ते प्रजापतेः प्रजानां भक्षणं चापि शशंसुस्ते दिवौकसाम् आश्रमद्वंसनं चापि परस्त्रीहरणं तथा। एवं प्रजा यदि त्वेष भक्षयिष्यति नित्यशः अचिरेणैव कालेन शून्यो लोके भविष्यति। वासवस्य वच श्रुत्वा सर्वलोकपितामहः रक्षांस्यावाहयामास कुम्भकर्णं ददर्शः। कुम्भकर्णं समीक्ष्यैव वितत्रास प्रजापतिः कुम्भकर्णमताश्वस्तः स्वयंभूरिदमब्रवीत् ध्रुवं लोकविनाशाय पौलस्त्येनासि निर्मितः तस्मात् त्वमद्य प्रभृति मृतकल्पः शैष्यसे।
ब्रह्मा शपापि भूतोत निपपातग्रतः प्रभो ततः परम संभ्रांतो रावणो वाक्यमब्रवीत् प्रवृद्ध कांचनो वृक्ष फलकाले निकृन्तये नप्तारं स्वकं न्याय्यं शप्तुमेवं प्रजापते न मिथ्यावचनश्च त्वं स्वस्यत्येव न संशयः कालस्तु क्रियतामस्य शयने जाग्रेण तथा रावणस्य वच श्रुत्वा स्वयं भूरिदमब्रवीत् शयिता ह्येष पशन्मासन् एकाहं जागरिष्यति एकेनाह्यात्वसौ वीरश् चरन् भूमिं बुभुक्षितः व्याप्तास्यो भक्षयेल्लोकान् संवृद्ध इव पावकः सोऽसौ व्यसनमापन्नः कुम्भकर्णमबोधयत् त्वत्पराक्रमभीतश्च राजा सम्प्रति रावणः स एष निर्गतो वीरः शिबिराद् भीमविक्रमः वानरान् वृषसंक्रुद्धो भक्षयन् परिधावति कुम्भकर्णं प्रतीक्षैव हरयोद्य प्रदुद्रुवुः कथमेनं रणे क्रुद्धुं वारयिष्यन्ति वानराः उच्यन्तां वानराः सर्वे यन्त्रमेतत्समुच्छ्रितम् इति विज्ञाय हरयो भविष्यन्तीह निर्भयाः विभीषणत्वच श्रुत्वा हेतुमत्सुमुखो सुखोद्गतम् उवाच राघवो वाक्यं नीलं सेनापतिं तदा गच्छ सैन्यानि सर्वाणि व्यूह्य तिष्ठस्व पावके द्वाराण्यादाय लङ्कायाश् चर्याश्चास्यात् संक्रमान् शैलशृङ्गानि वृक्षाश्च शिलाश्चाप्युपसंहरन् भवन्तः सायुधा सर्वे वानरा शैलपानयः राघवेण समादिष्टो नीलो हरिचमूपतिः शशास वानरानीकं यतावत् कपिकुञ्जरः ततो गवाक्षशरभो हनूमानङ्गतस्तथा शैलशृङ्गानि शैलाभा गृहीत्वा द्वारमभ्ययुः उपश्रत्य हरयोजितकाशिनः पादपैर अर्दयन् वीरा वानरा परवाहिनीं ततो हरीणां तदनीकमुग्रं रराजशैलोद्य तत् वृक्षहस्तं गिरे समीपानुगतं तत्यतैव महन्महाम्भोग महान्बोधर रजालमुग्रम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे एकषष्टितमः सर्गः।